स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूख विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ भद्रम् कर्णेभिः शृणुयामुदेवा भद्रं पश्ये माक्षभिर्जयतराः स्थिरैरङ्गै स्तुष्टुवा गुसस्तनूभिर्व्यसे महि देव हितं जदायुः सरदो अन्ति देवा जतरा नश्चक्राजरसन्तनू नाम पुत्रासो जत्र पितरो भवन्ति मानो मधियारिरिखता दुर्गन्तोः अदितिर्द्यौरादितिरन्तरिक्षमादितिर्माता स पिता स पुत्रः देवा अदितिः पञ्च जना अदितिर्जातमादितिर्जनि त्वम् ॐ द्यौः शान्तिरन्तरिक्षान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तेः सर्वज्ञं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि सुशान्तिर्भवतु ॐ गणान्त्वा गणपतिग्रुङ् हवामहे प्रियाणान्त्वा प्रियपतिग्रुङ् हवामहे निधिनान्त्वा निधिपतिगृं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् अम्बे अम्बे बालिके नमा नयति कश्चनाः सशस्त्यसुवकाः सुभद्रिकाम् मा ॐ लक्ष्मीनारायणाभ्याम् नमः ॐ उमामहेश्वराभ्यां नमः ॐ वाणीहिरण्यगर्भाभ्यां नमः ॐ शचिपुरुन्दराभ्यां नमः माता पित्री कमले ओम माता पितृचरण कमलभ्यो नम इष्ट इष्टेवताभ्यो नम ओं कुलदेवताभ्यो नम ओं देवताभ्यो नम ओम स्थान देवताभ्यो नम देवता देवता ओम वास्तुदेवताभ्यो नम ओम सर्वेभ्यो देवेभ्यो नम ओम सर्वेभ्यो ब्राह्मणेभ्यो नम ओम श्रीमन महागणाधिपत नम हाथ में पुष्प लेकर के गणेश जी को नमस्कार करिए ॐ सुमुखस्यैकदन्तश्च कपिलोगजकर्णक लम्बोदरस्य विकटो विघ्ननासो विनायक धूम्रकेतृगणाध्यक्षो भालचन्द्रो गजानन द्वादशैतानि नामानि पठे तृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे शङ्कटे चैवा विघ्नस्तस्ति न जायते वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा श्रीमन्महागणाधिपतये नमः